चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनम् स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटना स्वतन्त्रम् ते तन्त्रम् क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथरविशीतकिरणः स्मरो हंसः शक्रस्तदनु च परामारहरयः अमीहृल्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिम् लक्ष्मीम् त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वाम् चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरम् त्वम् शम्भोः शशिमिहिरवक्षोरुहयुगम् तवात्मानम् मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वाम् समरसपरानन्दपरयोः मनस्त्वम् व्योमत्वम् मरुदसि मरुत्सारथिरसि त्वमापस्त्वम् भूमिस्त्वयि परिणतायान्न हि परम् त्वमेव स्वात्मानम् परिणमयितुम् विश्ववपुषा चिदानन्दाकारम् शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थम् तपनशशिकोटिद्युतिधरम् परम् शम्भुम् वन्दे परिमिलितपार्श्वम् परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम विषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदम् व्योमजनकम् शिवम् सेवे देवीमपि शिवसमानव्यवसिताम् ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकम् भजेऽहंसद्वन्द्वम् किमपि महताम् मानसचरम् यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पय इव तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीम् ताम् च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारम् रचयति तटित्वन्तम् शक्त्या तिमिरपरिपन्थि स्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तव श्यामम् मेघम् कमपि मणिपूरैकशरणम् निषेवे वर्षन्तम् हरमिहिरतप्तम् त्रिभुवनम् तवाधारे मूले सह समयया लास्यपरया नवात्मानम् मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदय विधिमुद्दिश्य दयया सनाथाभ्याम् जज्ञे जनकजननी मज्जगदिदम् गतैर्माणिक्यत्वम् गगनमणिभिः सान्द्रघटितम् किरीटन्ते हैमम् हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलम् चन्द्रशकलम् धनुःशौनासीरम् किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तम् न स्तुलितदलितेन्दीवरवनम् घनस्निग्धश्लक्ष्णम् चिकुरनिकुरुम्बम् तव शिवे यदीयम् सौरभ्यम् सहजमुपलब्धुम् सुमनसो वसन्त्यस्मिन्मन्ये वलमथनवाटी विटपिनाम् तनोतु क्षेमम् नस्तव वदन सौन्दर्यलहरी परीवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरम् प्रबलकबरी भारतिमिरद्विषाम् वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यादलिकलभसश्रीभिरलकैः परीतन्ते वक्त्रम् परिहसति पङ्केरुहरुचिम् दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहन चक्षुर्मधुलिहः